संकटनाशन गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं
तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं भूमिनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं भूमिनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं भूमिनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं भूमिनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादश
द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं
सर्वसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् नवमं भालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये
प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम्
द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी
सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासम् स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् नवमं भालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासम्
स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिम्
यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते
सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् नवमं बालचन्द्रम् दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् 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 प्रणम्य शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासम्
स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनं सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरेन्नित्यम् आयुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्तं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं दशमं तु विनायकम् एकादशं गणपतिम्
नाच्य सर्वसिद्धिकरं परम् नाच विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् विद्यार्थी लभते बुद्ध्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु नैश्रमम् जपेन्मन्त्रं महावीर्यं विघ्नविघ्नेषु निःश्रमम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् सर्वसङ्कटनाशनम् सर्वाभीष्टफलप्रदम् इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः इदं स्तोत्रं पठेद्यस्तु भक्त्या बुद्धिसंयुतः स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् स सर्वसिद्धिमाप्नोति सर्वसङ्कटनाशनम् इति श्रीसङ्कटनाशनम् गणेशस्तोत्रम् गणेशस्तोत्रम् गणेशस्तोत्रम्